केयूरशिरसे स्वाहा। पञ्चामृतदयेन स्नापयामि। पूर्णकुम्भसुदकरेण स्नापयामि। ॐ देवतार्थे हृदि गन्धं नमो नमः। हृदि गन्धं नमः। हस्तं प्रक्षालय। शिरसे पुष्पाणि बहुषट्। शिरसे पुष्पाणि बहुषट्। धूपं स्वाहा। ॐ धूपं स्वाहा। धूपार्थे गन्धपुष्पे समर्पयामि। धूपदेवतार्थे नमो नमः। धूपदेवतार्थे गन्धपुष्पे समर्पयामि। धूपदेवतार्थे पूजान्ते आत्मविषं ଭଲ ତ। ଏଇ ମୋ ବାପାଟା କାହିଁକି ଏଇଠି ଝିଅ। पुत्रं पौत्रां तदैमे गणपते नमः। जच्छनं मेघा सिन्धु सागर निम्नगा कुख्यात सागर सप्ता सप्तादकमे वरुणस्य नमो नमः। ॐ सूर्य समारक्ष्य दिव शुक्र केतु रेतु प्रयोचन्तु मर्मामबलमूर्तमिद्राग्नि जमदूत वरुणलग्नादीपा शङ्कर पद्मजनि चङ्गतुमां पातु सर्वदा। कालेश्वरी नमस्तुभ्यो सर्वरूपप्रदायिनी स्थानं कामप्रदा देवी सदा मङ्गलकारिणी। स्थानेश्वरी नमस्तुभ्यो सर्वरूपप्रदायिनी स्थान कामप्रदा देवी सदा मङ्गलकारिणी। इति देवता चरणारविन्दरे दुर्वावदराख्यात पुष्पाणि भूषण हरिं लक्ष्मी नृसिंहदेवाय नमो नमः। ह्रीं भूर्भुवस्सुः सङ्कल्पं कुरुभ्यो वामहातं गृहीत्वा विष्णु पूजने विधियुग नमस्कार करन्तु। अभिवर्थे सिद्धार्थं पूजितुरासुरासुरैः सविघ्न विनाशाय गणाधिपते बाँतर देखाନ୍ତୁ। ଗଣାଧିପତେ ନମଃ। ଓಂ ବିଷ୍ଣୁ ବିଷ୍ଣୁ। ତାପରେ ଡାହାଣ ହାତ ରଖନ୍ତୁ। ଓಂ ବିଷ୍ଣୁ ବିଷ୍ଣୁ ଶୁକ୍ଲାମ୍ବରଧରଂ ବିଷ୍ଣୁ ଶଶିବର୍ଣ୍ଣ ଚତୁର୍ଭୁଜ ପ୍ରସନ୍ନ ବଦନାୟ ସର୍ବ ବିଘ୍ନ ପ୍ରଶାନ୍ତୟେ ସ୍ମୃତି ସକଳ କଲ୍ୟାଣ ମହାଜନ ଯତ୍ର ଜାୟତେ ପୁରୁଷୋତ୍ତମ ଦରିଦ୍ରಂ ବନ୍ଦାମି ଶରଣ। ଶଙ୍ଖ ଚକ୍ର ଗଦା ପାଣି ଦ୍ୱାରିକା ନିରୁଚିତ ଗୋବିନ୍ଦ ପୁଣ୍ଡରୀକାକ୍ଷ ରକ୍ଷ ମାଂ ଶରଣଂ ଗତ। ଓಂ ବିଷ୍ଣୁ ବିଷ୍ଣୁ। ହଁ, ମୁଁ ଯାଉଛି ଖୁଆଇଦେବି ତୋତେ। ଓಂ ବିଷ୍ଣୁ ବିଷ୍ଣୁ ବିଷ୍ଣୁ। ଅଦ୍ୟ ପୁଣ୍ୟାହନି ଭାରତ ଭୌମ ପ୍ରଦେଶେ ଭାଦ୍ରମାସି ଶୁକ୍ଳ ପକ୍ଷେ ହେଲା, ହେଲା। ଚତୁର୍ଦଶୀ ତିଥौ ତମେ ନିଅ, ମୁଁ ଯାଉଛି। କନ୍ୟା ଚନ୍ଦ୍ରମସୀ କନ୍ୟା ରାଶି ଭାସ୍କରେ। ଓಂ ଭୁବସ ଭୁବ କନ୍ୟା ଚନ୍ଦ୍ର ସିଂହ ରାଶି ଭୁବସ ଭୁବ କନ୍ୟା ରାଶି ଭାସ୍କରେ ସିଂହ ଚନ୍ଦ୍ରମସୀ। ଓମ ଭୁବସ ସିଂହ ଚନ୍ଦ୍ରମସୀ ବିଶ୍ୱକର୍ମ ଦେବତା ପୂଜା କର୍ମ ପ୍ରୀତ୍ୟାର୍ଥେ ତସ୍ୟ ଗୃହେ ପୂଜା କର୍ମାର୍ଥେ ଉତ୍ତରୋତ୍ତର କାମନାର୍ଥେ ତସ୍ୟ ବିଶ୍ୱକର୍ମା ପୂଜା ହୋମ ବୈଷ୍ଣବ ପୂଜା ଜଗନ୍ନାଥ ପୂଜା ପୂଜାର୍ଥେ ସଂକଳ୍ପं କରିଷ୍ୟ। ଶୁଭମତୁ ଶୁଭାନେବ ଯଥାବର୍ତ୍ତିତେଷୁ ଭୌମାଦି ଗ୍ରହ ଯୁଗ କରଣ କାଂଶକେଷୁ ବିଧି ବିଶେଷଣ ବିଶିଷ୍ଟାୟାং ପୁଣ୍ୟ ପୁଣ୍ୟତୀର୍ଥ ପୁଣ୍ୟ କାଶ୍ୟପପୁତ୍ରସ୍ୟ ଗଙ୍ଗାଧର ବୀରମାର୍ତେ ତସ୍ୟ ପାଦପାଦସ୍ୟ ପର୍ଯ୍ୟନ୍ତ ଶିରଠାରୁ ପାଦ ପର୍ଯ୍ୟନ୍ତ ଆପଦ ବିପଦ ସନ୍ନିଧି ବୁଦ୍ଧି ବିଦ୍ୟା ଜ୍ଞାନ ସ୍ଥୂଳ ଶରୀର ଆରୋଗ୍ୟ ଲାଭାର୍ଥେ সকল ଇଷ୍ଟ କନ୍ୟାର୍ଥେ ଯନ୍ତ୍ର କର୍ମ ପ୍ରୀତ୍ୟାର୍ଥେ ଉତ୍ତର କାମନାର୍ଥେ ସଂକଳ୍ପ କରିଛ। ଶୁଭାନେବ। ఓం జగ్రాగతో ମୁଣ୍ଡିଆ ମାରି ମୋତେ ଦିଅ। ବ୍ରାହ୍ମଣେ ସମର୍ପୟାମି। ନମୋ ବ୍ରହ୍ମଣେ ଦେବାୟ ବ୍ରାହ୍ମଣ ହିତାୟ ଚ ଜଗଦିତାୟ କୃଷ୍ଣାୟ ଗୋବିନ୍ଦାୟ ନମୋ ନମଃ। ଯେ ଭୂତା ଭୂତଚିତା ଯେ ଭୂତା ବିଶ୍ୱକର୍ତ୍ତାର ପ୍ରସନ୍ତୁ ते ସତ୍ୟ ଶିବା ଜୟ ଜଳ ଅଭିମନ୍ତ୍ରଣେ ବିନିଯୋଗ। ଗଙ୍ଗେ ଚେ ଗୋଦାବରୀ ସରସ୍ୱତୀ ନର୍ମଦା ସିନ୍ଧୁ କାବେରୀ ଜଳସିନ୍ଧି ସଲିଲି କୁରୁକ୍ଷେତ୍ରେ ଗଙ୍ଗା ଗୟା ପ୍ରଭାସ ପୁଷ୍କରେ ତାନି ପୁଣ୍ୟତୀର୍ଥାନି ମୁଦ୍ରାଂ ପ୍ରଦର୍ଶେ। ଜଳ ଅଭିମନ୍ତ୍ରଣେ ବିନିଯୋଗ। ओम घंटने पूजने विनियोग जगद्ध्वनि घंट गंध पुष्पय नमो नमः किंचित यते घंटने वादने समर्पयामि। घंटं चालयते। ओम धात्री भारती गंगा जमुना सरस्वती सरस्वती गंगा प्रकृतवे भगवती कृपासारे त्वजे मन्दाकिनी तथा सर्वसो सुमन्तुक्ता भृङ्गारो स्थापय मन्त्रपुष्पजलेन स्नानं समर्पयामि। विश्वकर्मणे नमः। ओम गं ब्रह्मा वरुणेन्द्र रुद्रमृत स्तने वेदे साङ्ग प्रदकमुपनिषदन्ति गायन्ति च समागा व्याकरणपदगतेन मनसा पश्यन्ति तं योगिनो यच्छन्दगणविदो सुरसुरगणा देवाय तस्मै नमः। तव श्रीचरणारं ध्यानपुष्पं समर्पयामि। ॐ भुवस्सदेवतावां यत्रागच्छन्यः क्षयतिष्ठत्राधिष्ठानं यजमानस पूजां गणनया शरणमं आसने उपविश्य पादासने नमो नमः। पादाम्बुजे अर्घ्यं शिरसे स्वाहा। ॐ अर्घ्यं शिरसे स्वाहा। देवतार्थे पूजार्थे पञ्चामृतजलेन स्नापयामि। पुण्यकुम्भसुदकजलेन स्नापयामि। देवतार्थे पूजान्ते हृदिगन्धं नमो नमः। हृदिगन्धं नमः। हस्तं प्रक्षालय भोवस्व शिरसे पुष्पाणि भवसत् धूपं स्वाहा। उठौनाहाନ୍ତି ଠାକୁରଙ୍କ ପାଖକୁ। शिरसे पुष्पाणि स्वाहा। धूपं स्वाहा। धूपपत्याञ्चे आचमन्यं स्वाहा। दीपं स्वाहा। दीपपत्याञ्चे समर्पयामि। दीपपत्याञ्चे आचमन्यं स्वाहा। जप संस्कृति नैवेद्येन नमस्कार करोमि। क्षण क्षणस्यैव ताडनं चावगुण्डनं समुद्राङ्गते विश्वकर्मणाय विद्महे ब्रह्मपुत्राय धीमहि तन्नो विश्वकर्मा प्रचोदयात्। ପାଣି ପକେଇ ଉପରକୁ ଛାଡ଼ି। प्राणाय स्वापनाय स्वाध्यानाय समानाय उदानाय समानाय सम्पादित नैवेद्य विधानमसि सुदानम अमृत विधानमसि नैवेद्य प्रत्यांचे आचमन्यं सुधा पुनराय आचमनीये नमो नमः। କାଠ ଗୁଣ୍ଡ ଆଣି ରଖିଛନ୍ତି। ହରି ଓಂ। ନୀଳାଦ୍ରୁ ଶଙ୍କ ମଧ୍ୟେ ଶତଦଳ କମଳେ ରତ୍ନ ସିଂହାସନସ୍ଥ ସର୍ବାଳଙ୍କାର ଯୁକ୍ତಂ ନବଘନ ରୁଚିର ସଂଯୁକ୍ତଂ ଜାଗ୍ରନ୍ୟେନ ଭଦ୍ରୟା ବାମଭାଗେନ ରଥଚରଣଯୁକ୍ତ ବ୍ରହ୍ମରୁଦ୍ର ବନ୍ଦ୍ୟଂ ବେଦାନାଂ ସକଳ ଗୁଣଯୁକ୍ତ ବ୍ରହ୍ମଦାରୋ ସ୍ମରାମି। ବ୍ରହ୍ମଦାରୋ ସ୍ମରାମି। ଭୁବସ୍ବ ଚତୁର୍ଧାମୁଖ ଧ୍ୟାନ ପୁଷ୍ପं समर्पयामि। आवाहमि अत्र गच्छ इह गच्छ इह तिष्ठ अत्राधिष्ठानं यजमान पूजानां आसन कुशलैद्यो आसन उपविश्य पादासने नमो नमः। पाद्यं नमः। अर्घ्यं शिरसे स्वाहा। पञ्चामृतजलेन स्नापयामि। पुण्यकुम्भ सुदुदकजलेन स्नापयामि। देवतार्थे हृदि गन्धं नमो नमः। प्रक्षालय शिरसे पुष्पाणि पौषड धूपं स्वाहा। धूपमाल्यार्पणार्थे आचमन्यं सुधा। दीपं स्वाहा। दीपमाल्यार्पणार्थे आचमन्यं सुधा। जप संस्कृति नैवेद्य नमस्कार क्षण प्रक्षण ताडनां च अपगुण्णन धेनुद्रामचिकृत्य परं कर्णादशमुद्रां दारुरूपाय विद्महे जगन्नाथाय धीमहि तन्नो ब्रह्म प्रचोदयात्। प्राणाय स्वापनाय ज्ञानाय समान विधान प्रमुखं आचमन्यं सुधा। ओम अग्निनामाग्ने नमः। अग्निनामाग्ने वैश्वनर देवता भुनम वैश्वनर देवता वाहमि अत्रागच्छन् यः गच्छ यः तिष्ठ अत्राधिष्ठानं गुरुममजुमानस्य पूजनं गृहाणं देवता पूजार्थे अग्निपाठं सचन्दन गन्धपुष्पं समर्पयामि। अग्निनामाग्ने देवताय नमो नमः। आवाहमि अत्रागच्छन् यः गच्छ यः तिष्ठ अत्राधिष्ठानं गुरु। मम यजमान पूजानं गृहाणां देवतार्थे तिथ्यार्थे एतं आसने नमः आसने प्रविश्य नमस्कार करो। पादाभ्य नमः पादाम्बुजे अर्घ्यं शिरसे स्वाहा। पञ्चामृतजलेन स्नापयामि। पुनः पुनः सुदुःखजलेन स्नापयामि। देवतार्थे तिथ्याञ्च हृदि गन्धं नमः। हस्तक प्रक्षालय भोगवस्व शिरसे पुष्पाणि भोगस्व शिरसे पुष्पाणि शिरसे पुष्पाणि भोगस्व। धूपं स्वाहा। दादा, ये- दीपं स्वाहा। दीपमाल्यापनार्थं କର୍ପୂର, କର୍ପୂର ବାପାଙ୍କ ପାଖରେ। ଜପ ସଂସ୍କୃତି ନମ ନୈବେଦ୍ୟ ନମ ଭିକ୍ଷାଣ ଦକ୍ଷିଣଶ୍ଚୈବ ତାଡ଼ନାଂ ଚାପଖଣ୍ଡନ ଧେନୁମୁଦ୍ରାମୂର୍ତ୍ତିକୃତ୍ୟ ପରମିକନ୍ନାଂ ଦଶମୁଦ୍ରାଙ୍ଗର୍ଷେ ଅଗ୍ନିନାମାଗ୍ନେ ନମ ବନ୍ୟଦେବତାୟ ବିଦ୍ମହେ ଅଗ୍ନିଦେବାୟ ଧୀମହି ତନ୍ନୋ ଅଗ୍ନି ପ୍ରଚୋଦୟାତ୍। ନୈବେଦ୍ୟ ବିଧାनं ଶ୍ରୀମୁଖ ଆଚମନ୍ୟଂ ସୁଧା ପୁନରାୟ ଆଚମନ୍ୟ ନମସ୍କାର। କର୍ପୂର ପ୍ରଦୀପ ମୟା ନିବେଦିतं ଭକ୍ତାନାं ଦୀପୟ ଭୋ ଭୋସ୍ୱ ଦୀପଧାରାର୍ଥେ ଗନ୍ଧପୁଷ୍ପୟं ସମର୍ପୟାମି। ନିଜ ଘରେ ବୁଲେଇଣି। ହରି ଓମ୍। ଆଗ ଠାକୁରଙ୍କ ପାଖରେ ବୁଲି। ଘରୁ ବୁଲି ଆଣିକି ବାହାରକୁ। ଅଗ୍ନି ସଂସ୍କାର ଯୁଗ କୁଶତ୍ରୟ ଗୋମୟ ଦକେନ ଉପଲଭ୍ୟ ପ୍ରଥମ କୁଶତ୍ରୟଣ ଉଲ୍ଲେଖ୍ୟ ଉଲ୍ଲେଖ୍ୟ ଅଭକ୍ଷ୍ୟ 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 ଅପର କୁଶତ୍ରୟଣ ପ୍ରବ୍ୟାତ୍ମଗ୍ରୀଜମ ରାଜା ଗଚ୍ଛତୁରି ଦେବାୟো ନିତରୁ ଜାତବେଦା ଦେଖୁପୁତ୍ର ଏସୁ ଦେବା ପ୍ରତିଶୁନ ସର୍ବେ ପୂର୍ବେ ଯାନ୍ତ ସର୍ବେ ଅନ୍ତ ସଜନ ମାନ ତିଷ୍ଠତି ବସତୁ। ମୁଖ ନମସ୍କାର। ଅଗ୍ନି ସଂଯୋଗ ବିଧି ଯୁଗ ॐ भुवस अग्नि पञ्चाकर मन्त्रस्य विरूपाक्षरोषि तिष्ठुछन्द अग्निदेवता अङ्गबीजङ्गमं शक्ति दधियुक्तं मृत अग्निकल्लरे अग्नियुगः। ଏଟା ମୁଁ ଏଇଟା ନାଇଁ ତ। ଆପଣଟା ରହିଯାଇଛି ସେ ଆପଣଟା ହେଲାଣି ଆଉ ଆପଣଟା ହେଉଛି କିଛି ସେ ଭାଇନା ମାଗି ନେଲା। ମାଗି ନେଇଗଲ? ନା, ପୂଜାକୁ ଏବେ ନେଇଛି ମ ଫେରାଳି ଫେରା। ହଁ, ସେଥିରେ ମାନେ ପତଳା ତ, ସେଥିରେ ଘିଅ ବାହାରିବାକୁ ଭାରି ସମୟ ଲାଗେ। ବୁଲେଇ ଆଣି ହରି ଓಂ ଭୋ ଭୁବସ୍ୱ ଅଗ୍ନି ପଞ୍ଚାଗ୍ର ମନ୍ତ୍ରସ୍ୟ ବିରୂପାକ୍ଷ ଋଷି ତିଷ୍ଠୁ ଛନ୍ଦ ଅଗ୍ନି ଦେବତା ଅଙ୍ଗ ବୀଜ ମଂ ଶକ୍ତି। ପଛଆଡ଼େ ଅଛି ପଛ। ସବୁ ଲାଗିଯିବ ଆରାମ। ଅଗ୍ନି ବୀଜଂ ଅଙ୍ଗ ବୀଜଂ ମଂ ଶକ୍ତି ଦଧି ଉତ୍ତମ ଉତ୍ତମ ଅଗ୍ନି କଲରେ ବିନିଯୋଗ ଅମ ମୁଷ୍ଟ୍ୟାଭ୍ୟାଂ ନମ ତର୍ଜନଭ୍ୟାଂ ସ୍ୱାଂ ମଧ୍ୟାଭ୍ୟାଂ ମୁଷ୍ଟନାଦିକା ହୁଁ କନିଷ୍ଠାଭ୍ୟାଂ ପଟଷ୍ଠାୟ ପଟ ଅବକୁଣ୍ଡନ କୁଣ୍ଡନ ମୂର୍ତ୍ତିକରଣ ପରମିକନ୍ନାନି ଦଶ ମୁଦ୍ରାଂ ଦର୍ଶୟତେ। ବୈରାଗ୍ୟ ନମ ଜ୍ଞାନାୟ ନମ ଧର୍ମାୟ ନମ ଐଶ୍ୱର୍ଯ୍ୟା ନମ ବ୍ରହ୍ମଣେ ନମ ମଧ୍ୟେ ମହାଲକ୍ଷ୍ମୀ ଦେବେ ନମୋ ନମ। ହରି ଓಂ ଭୂ ସ୍ୱାହା। ଇଦଂ ଭୂ ଓଂ ଭୁବ ସ୍ୱାହା। ଇଦଂ ଭୁବ ଓଂ ଭୁବ ସ୍ୱାହା। ଇଦଂ ଭୁବ ସ୍ୱ ଓଂ ଭୁବ ସର୍ବ ସର୍ବ ପୀତାମ୍ବର କନକ ଭରଣ ଭୂଷିତଂ ଶୀତ ପଦ୍ମାସନମେଷାରୂଢ଼ ଯଜ୍ଞ ଧ୍ୟାନ ପୁଷ୍ପ ସମର୍ପୟାମି। ଯଜ୍ଞ ଦେବ ଦେବତା ବିଭିନ୍ନ ଧ୍ୟାନ ପୁଷ୍ପ ଦେବତା ବାହମି। अत्र आगच्छन् इह गच्छ इह तिष्ठ अत्र अधिष्ठानं गुरु जजमानं पूजानं गृहाणं आसनमासनोपविश्य पादासने नमो नमः पादाम्बुजे ॐ अर्घ्ये अङ्ग शिरसे स्वाहा। ॐ पञ्चामृतजलेन स्नापयामि, पञ्चामृतजलेन स्नापयामि, पूर्णकुम्भ सुगन्धकजलेन स्नापयामि। देवतार्थे हृदि गन्ध नमो नमः हृदि गन्धन हस्तमुपक्षालय भो शिरसे पुष्पाणि वर्ष, शिरसे पुष्पाणि धूपं स्वाहा। धूपार्थे समर्पयामि, धूपार्थे आचमन्यं स्वाहा। ॐ भुवस धूपार्थे आचमन्यं सुरा दीपं स्वाहा। दीपपत्यांचे समर्पयामि, दीपपत्यांचे आचमन्यं स्वाहा। नैवेद्य संस्कार भिक्षण प्रक्षण शैव ताडन चाप मुद्रा କଦଳୀ ପତ୍ର ଆଣ, ପଛ ପଟେ। ଏଇଟା ଟିକେ ଦରକାର ଛୋଟ ଜାଗା। हरि ओम नैवेद्य संस्कार वीक्षण प्रक्षण शैव ताडनं चाप। प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा। सम्पादित नैवेद्य विधानमसि सुधा नमः। हरि ओम भगवस्व नैवेद्य विधानमसि सुधा नमः। वासुदेवं नमामि। नैवेद्य समर्पयामि। नैवेद्य प्रत्यान्ते आचमन्यं स्वाहा। पुनराय आचमन्ये नमो नमः। हरि ओम भुवस्व, हरि ओम भुवस्व। अग्नि संजोग विनिजुआ अग्नि प्रज्वलितं वन्दे जातवेदान्तासन हिरण्यवर्ण परिजो संजो विश्वमुख। ओम भुवस्व भुवः। अग्नि वरुण वायु कुबेराय स्वाहा, प्रजापते स्वाहा, अग्नाय स्वाहा, सोमाय स्वाहा। उमे सन्तुष्टो वरदो हस्ते ध्यान पुष्पं गृहीत्वा ओम करपां स्थूलतनो गजेन्द्रवदलं लम्बोदर सुन्दरं चन्दनकमधुगन्धमधुपव्याढूढमन्नाथं तं ताघातनिवारितैवरै सिन्दूरसुभाकरं वन्दे सरस्वतगणपति सिद्धिप्रदं कामदं भुवस्व। हरि ओम भुव भुव स्व। ओम गणपते स्वाहा। गणपते नमस्कार करियो। ओम भुव स्व भुवः। लंबुधराय स्वाहा, लंबुधराय। वक्रतुंडाय स्वाहा, वक्रतुंडाय। गिरिवदनाय स्वाहा, गिरिवदनाय। गजाननाय स्वाहा, गजाननाय। एकदन्ताय स्वाहा, एकदन्ताय। ओम भुव स्व पार्वती पुत्राय स्व पार्वती पुत्राय। ओम भुव स्व हरपुत्राय स्वाहा, हरपुत्राय। कार्तिक भ्राताय स्वाहा, कार्तिक भ्राताय। वत्सवानाय स्वाहा, वत्सवानाय नमो नमः। भूमे सन्तुष्टो वरदो यज्ञते क्रियते कामः सुखिनो भव। मुण्डते कान्तु सुखिनो भव। ॐ यावतेषां द्वयेतेषां कृततेषां पराजये जस्मिन्दुरु श्यामहृदयस्मिन् विश्वकर्मण देवताभ्यो नमो नमः। नमो विश्वकर्मणाय स्वाहा। विश्वकर्मणाय ॐ भुवः ब्रह्मपुत्राय स्वाहा। ब्रह्मपुत्राय तस्य भूभुवः ନିଅ। तस्य विश्वकर्मणः स्वतन्त्रदेवता पित्र्यार्थे स्वाहा। ଘାସଟା ପଡ଼ିବ। तस्य इष्टदेवता गुरुदेवाय स्वाहा। ॐ वासुदेवाय स्वाहा। भूमे सन्तुष्टो वरदेव दद्यते कृते काम सुखिनो भव मुण्डनं सुखिनो भव। ଆଜ୍ଞା ଧରନ୍ତୁ। ଯାହା ଫଳାନି ଯାହା ଫଳା ପୁଷ୍ପାତ ପୁଷ୍ପାଣି ପଞ୍ଚମ ବୃହସ୍ପତେ ଭୋ ଭୁବସ୍ସ ଅଗ୍ନି ବୈଷ୍ଣରାୟ ଦେବତାର୍ଥେ ପୁଣ୍ୟାତି ବିଶ୍ୱକର୍ମ ପୂଜାର୍ଥେ ନାରିକେଳ ଫଳଦାନ ସର୍ବେ ମୁଣ୍ଡିଆ ମାରନ୍ତୁ। ନାରିକେଳ ଫଳଦାନ ସେପଟେ ହସ୍ତ ବଢ଼େଇ ସମସ୍ତ ହସ୍ତ ମୁଣ୍ଡିଆ ମାରି ହରି ଓಂ ଭୁବସ୍ସ ନମସ୍କାର କରନ୍ତୁ। ଫୁଲଟି ଧରନ୍ତୁ। ॐ हरि ओं चतुर्धामजगन्निरान्तरनिवासाय नित्याय नारायणं बलभद्रसुभद्राभ्यां जगन्नाथाय नमो। जगदानन्द कन्दाय च प्रणतास्यहराय च श्रीक्षेत्रनिवासाय जगन्नाथाय हरि ओं अरुणस्तम्भाय स्वाहा। अरुणस्तम्भाय नमस्कार करतो। गरुड देवता विश्वायतं गरुड देवताभ्यो नमो नमः। पतित पावन सहितं पतित पावनाय नमः। द्वाविंश पाचाय नमः। द्वादश ज्योतिर्लिंगाय स्वागतं द्वादश ज्योतिर्लिंगाय नमः। ओम भुवस्व भोग भट्ट जगन्नाथ भट्ट जगन्नाथाय नमः। ईशानेश्वराय महादेवाय स्वागतं ईशानेश्वर महादेवाय नमो नमः। हरि ओम भो भुवस्व सत्यनारायण स्वागतं सत्यनारायण नमः। ओम भो भुवस्व भुवः ओम भट्ट गणेशाय स्वागतं भट्ट गणेशाय नमः। लोकनाथेश्वराय स्वागतं लोकनाथेश्वराय नमः। कपालमोचनेश्वराय स्वागतं कपालमोचनेश्वराय नमः। सर्वमङ्गलादेवी स्वागतं सर्वमङ्गलादेवी नमः। महामृत्युञ्जय नमः। ओम भुवस्व अनन्तनारायण अनन्तनारायण नमो नमः। जय विजय स्वागतं जय विजय नमः। ब्रह्मा विष्णु महेश्वर ब्रह्मा विष्णु महेश्वर देवताभ्यो नमो नमः। ओम भूर्भुवस्सुः शालग्राम देवता शालग्राम नमः। रत्नसिंहासनाय नमः। ओम भूर्भुवस्सुः मणिमण्डपाय स्वागतं मणिमण्डपाय नमः। ओम भूर्भुवस्सुः बलभद्र देवताय बलभद्र देवताय नमः। देवी सुभद्राय स्वागतं सुभद्राय नमः। जगन्नाथ देवताय स्वागतं जगन्नाथ देवताय नमः। ओम मे सन्तुष्टो वरदो भव दद्यते प्रीति काम सुखिनो भव। ओम मुक्तिमण्डपाय स्वागतं मुक्तिमण्डपाय नमः। रोहिणीकुण्डाय स्वागतं रोहिणीकुण्डाय नमः। पीठे विमलाय स्वागतं विमलाय नमः। ओम भुव स्वाहा भुव राधा कृष्ण संतान गोपाल नमो नमः। ओम भुव स्वाहा इदं भुव नृसिंह नारायण वीर संकटमोचनाय नमो नमः। ओम नीलमाधवाय नमः। सन्तान भुव स्व बेढा कालदेवी नमः। पीठे महालक्ष्मी देवी नव्यादि नमः। देवता स्वाहा इदं सती देवी स्वाहा पुण्यवासी देवी स्वाहा एकादशी नारायणाय स्वाहा। ओम समनाथ देवता स्वाहा श्रीदेवी स्वाहा भूदेवी स्वाहा। ओम मे सन्तुष्टो वरदो भव दद्यते काम सुखिनो भव। नीलचक्राय स्वाहा नीलचक्र ध्वजाय स्वाहा कपिध्वजाय स्वाहा। ओम आभावी देवता स्वाहा। ओम दद्यते गणे नारायण रुद्रे अंबिके महास्वता भिन्न विभिन्न न कर्तव्य पंचदेव विचार्थ अग्नाय स्वाहा। अग्नाय नमो नमः। ଆଉ ଦବାର ଅଛି କାହାକୁ? ଆପଣଙ୍କର ଆଉ କାହାକୁ ଗୋଟେ ଭାବୁଛନ୍ତି କି କୋଉ ଠାକୁରଙ୍କୁ ଦବା ପାଇଁ? ଆହୁତି ଆହୁତି ସବୁ ଦେଇଦେଲେ। ଆପଣଙ୍କର ଟିକେ ଭାବୁଛନ୍ତି ଗ୍ରାମ ଦେବତୀ ଦେହ ଗ୍ରାମ ଦେବତୀ କହୁନାହାନ୍ତି ଆପଣ କାହାର? ଗାଁର ଗାଁ ଗ୍ରାମ ଦେବତୀ ନାଁ କହିଲେ ସେ ସେଇ ହିସାବରେ ଗ୍ରାମ ସେ ନା କଣ? ନାଁଟା ଜାଣିଛ? ସେ ହେଉଛି ବାଦି। ବାଗଦେବୀ ସ୍ୱାହା ବାଗଦେବୀ ଦେବୀ ଗ୍ରାମ ଦେବୀ ଦେବୀ ସ୍ୱାହା ଭୁବନେଶ୍ୱରୀ ସ୍ୱାଗତ ଭୁବନେଶ୍ୱରୀ ଏଠି ଦେଇଦେଲା ଭୁବନେଶ୍ୱରୀ ଦେବୀ ମା କୁଚଳେଇ ଦେବୀ ସ୍ୱାଗତ କୁଚଳେଇ ବାସନ୍ତ ଯାକ ବାସନ୍ତ ଦେବୀ ଛିଡ଼ା କରନ୍ତୁ। ଏହା ହେଉଛି ତେବେ ଭଗବାନ ଯେତିକି ଅଛି ଅଗ୍ନି ପଞ୍ଚଳିତ ବନ୍ଦେ। जातवेदाहुतासन हिरण्यवर्ण सविदु विषु पुनर्दपि परापत सुपुना पुनरापत देवतां पुनर्दपेन पुण्ये बहु। ମା, ଏଇଟା କ୍ଷୀର ଆଣିକି ଦେ। ନମ ଭିକ୍ଷାଂ ଭିକ୍ଷାଂଶ୍ଚୟ ମିତ୍ରାଂ ଗଚ୍ଛେ ବୈରାଗ୍ୟ ନମ, ଜ୍ଞାନାୟ ନମ, ଧର୍ମାୟ ନମ, ସୂର୍ଯ୍ୟାୟ ନମ, ବ୍ରହ୍ମଣେ ନମ। ମଧ୍ୟେ ମହାଲକ୍ଷ୍ମୀ ଦେବୀ ଦେବା ଦେବୀ। ପଛପଟେ ହରି ଓಂ ଭୁବସ୍ୱ ଗଣେଶ ଚନ୍ଦ୍ରବଳି ନୈବେଦ୍ୟ ସମର୍ପୟାମି। ଚନ୍ଦ୍ରବଳି ଦେବତାର୍ଥେ ନୈବେଦ୍ୟ, ଚନ୍ଦ୍ରବଳି ଦେବତାର୍ଥେ ନୈବେଦ୍ୟ। ଦେବତା ଆଚମନୀ କର୍ପୂର ପାଇଁ ନା? ସେ କପ୍ ଅଛି, କାଗଜରେ ହବ, ସେଥିରେ ହବ ନା ଆଉ ଆଣିବି? ଏଇ। ଆଳତିଟା ଅଲଗା ଦିନ। ଦେବତା ବିଦ୍ୟାର୍ଥୀ ସମର୍ପୟାମି ବାସୁଦେବ। ଭଗବାନ କର୍ପୂର ଗୌରଂ କରୁଣା।